महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे
नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च
च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल। रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादशनामानि कपीन्द्रस्य महात्मन। स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल। रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादशनामानि कपीन्द्रस्य महात्मन। स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल। रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादशनामानि कपीन्द्रस्य महात्मन। स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल। रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम।
दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन
हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि  कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले
तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मण
तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन
लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जना सूनु वायुपुत्रो महाबल रामेष्टफाल्गुण सख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जना सूनु वायुपुत्रो महाबल रामेष्टफाल्गुण सख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जना सूनु वायुपुत्रो महाबल रामेष्टफाल्गुण सख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन
रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्।
नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च य पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च
च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं
सुग्रीवस्य दर्पः एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। राजद्वारे गभरे च भयं नास्ति कदाचन। हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षो मितविक्रम। उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। एवं द्वा
लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन हनुमानञ्जनसूनु वायुपुत्रो महाबल रामेष्टफाल्गुणसख पिङ्गाक्षोमितविक्रम उदधिक्रमणश्वैव सीताशोकविनाशन लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः एवं द्वादश नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्राकाले च य पठे तस्य सर्वभयं नास्ति रणे च विजयी भवेत् राजद्वारे गभरे च भयं नास्ति कदाचन